नमस्काराः मित्राणि। बहूनां दिवसानां व्यवधानेन अद्य पुनः एकवारं सिद्धान्तकौमुद्याः वादिप्रकरणपाठे वयं संगताः स्मः। विगते पाठे अज गतिक्षेपणयोः इति धातोः लटि लकारे रूपाणि उक्त्वा लिटि लकारे रूपाणि उच्यमानानि आसन्। तत्र अजेर्व्यघञपोः इति सूत्रं व्याख्याय प्रथमपुरुषस्य त्रिषु वचनेषु रूपाणि साधितानि, तथा हि अज धातोः लिटि लकारे धातोः स्थाने अजेर्व्यघञपोः इति सूत्रेण वि इति आदेशे कृते प्रथम पुरुषैकवचने विवाय, द्विवचने विव्यतुः, बहुवचने विव्युः इति रूपाणि भवन्ति। तानि साधितानि। अग्रे मध्यम पुरुषैकवचने रूपं वक्तव्यं, साधनीयं च। अज धातोर्लिटि लकारे लिटः स्थाने मध्यम पुरुषैक वचने सिपि प्रत्यये विवक्षिते सति अजेर्व्यघञपोः इति सूत्रेण अर्धधातुक विवक्षायां धातोः स्थाने वि इति आदेशो भवति। वि इति आदेशे कृते लिटः स्थाने मध्यम पुरुषैक वचने सिपि आदेशे, सिपः स्थाने थलि आदेशे अनुबंध लोपे वि फ इति रूपं जातम्। धातोर्द्वित्वे अभ्यासे ईकारस्य ह्रस्वः इति सूत्रेण ह्रस्वादेशे वि वि फ। अस्याम् अवस्थायां फ प्रत्ययः वलादिः आर्धधातुकः वर्तते। अतः तस्य आर्धधातुकस्येट् वलादेः इति इडागमः प्राप्तः। किन्तु वि धातुः यः आदेशः अस्ति सः अनुदात्तो वर्तते। अजन्तेषु ये परिगणिताः सन्ति ते उदात्ताः सेटकाः सन्ति। तेभ्यः परिगणितेभ्यः अन्ये धातवः अनुदात्ताः अर्थात् अनिट्काः भवन्ति। ऊ दृढिदन्तैर्यौति रूक्ष्णु शीं स्नु नु क्षु श्वे ढीं श्रीभिः वृङ् व्रियभ्यां च विनयिकाचो जन्तेषु निहताः स्मृताः। ऊद्रिदन्तेभ्यः ऊद्रिदन्तेत्यादिभ्यः धातुभ्यः अन्ये ये धातवः अजन्ताः उपदेशे एकाचः ते अनुदात्ताः भवन्ति। वि धातुः ऊदृढिदन्तादि धातु भिन्नः अस्ति, एकाच अस्ति। अतः अयम् अनुदात्तः वर्तते। अनुदात्तत्वात् एकाच उपदेशे नुदात्तात् इति सूत्रेण इण निषेधः प्राप्तः। तं निषेधं बाधित्वा इटो विधानार्थं सूत्रमस्ति। किं सूत्रमस्ति? क्री श्री भ्री व्री स्तु द्रु श्रु श्रुवो लिटि। सूत्रे पदद्वयं वर्तते। क्री श्री भ्री व्री स्तु द्रु श्रु श्रुवः
इति एकं पदम्। क्री श्री भ्री भ्री स्तु द्रु श्रु श्रु इत्येतेषां समाहारद्वन्द्वो वर्तते। तस्मात् समाहारद्वन्द्वात् पञ्चम्येकवचने रूपमस्ति। क्री श्री भ्री भ्री स्तु द्रु श्रु श्रुवः। अग्रे वर्तते लीटि सप्तम्येकवचनं, सा च सप्तमी षष्ठ्यर्थे वर्तते। अत्र अनुवृत्तयः सन्ति। कस्य अनुवृत्तिरस्ति? नेड् वशीकृति इति सूत्रात् न इत्यस्य इट् इत्यस्य च अनुवृत्तिरस्ति। तर्हि सूत्रस्य अर्थः कः जायते? एभ्यो लिटः इण् न स्यात्। एभ्यः क्रादिभ्यः क्री श्री भ्री भ्री स्तु द्रु श्रु श्रु एतेभ्यः अष्टाभ्यः धातुभ्यः परस्य लिटः लिडादेशस्य वलाद्यार्धातुकस्य इडागमस्तु वलाद्यार्धातुकस्य भवति। लिडादेशस्य वलाद्यार्धातुकस्य इडागमो न भवति इति सूत्रस्य अर्थः। पूर्वं तु उक्तम् एका च उपदेशेनुदात्तात् इति सूत्रेण प्राप्तम् इण निषेधं बाधित्वा इड विधानार्थं सूत्रम् उच्यते। परन्तु एतदपि सूत्रम् इण निषेधम् एव वदति। कथम् इद विधानं भविष्यति? तत्र विचारणीयम् यद् अनेन सूत्रेण क्री श्री भ्री भ्री स्तु द्रु श्रु श्रु इत्येतेषाम् अष्टानां धातूनां इणनिषेधः क्रियते। परन्तु तेषां तु इणनिषेधः पूर्वतः एव सिद्धः। कथं सिद्धः? क्री धातुः अनुदात्तः। ऊद्रिदन्तादि भिन्नः क्री धातुः अनुदात्तः अस्ति। क्री शब्देन गृह्यमाणौ द्वौ धातु स्तः। क्रिय हिंसायाम् इति एकः स्वादिः कृणोति कृणुते, अपरश्च डुक्रिय करणे तनादिः करोति कुरुते उविकरण द्वौ धातुस्तः क्री शब्देन गृह्यमाणौ। एवमेव श्री शब्देनापि द्वौ धातु गृह्येते। श्रीगतौ द्वादिः सरति परस्मैपदी एकः। श्रीगतौ जुहोत्यादिः ससर्ति अयमपि परस्मैपदी द्वितीयः। भ्री शब्देन द्वौ धातु गृह्यते। डुभ्रिय धारण पोषणयोः। जुहोत्यादिः बिभर्ति बिभ्रीते। भ्रिय भरणे भ्वादिः भरति भरते। एवं ब्री शब्देनापि द्वौ धातु गृह्यते। ब्रिंग संभक्तौ क्रियादिः आत्मनेपदी ङत्वात् गृणीते। अस्यैव प्रयोगः अस्ति तत्र श्लोके सहसा विदधि तनक्रियामविवेकः परमापदां पदं वृणते हि विमृश्यकारिणं गुणलुब्धाः स्वयमेव संपदः। वृणते
वृणीते, वृणाते, वृणते। लटी लकारे प्रथम पुरुष बहुवचने रूपमस्ति वृणते। केचित् जनाः भ्रान्त्या वृणुते इति पठन्ति, तत् अशुद्धं। वृणुते इति नास्ति। वृणुते इति रूपं तु प्रथम पुरुषैकवचने अस्ति। तत्र कर्तृपदम् अस्ति बहुवचनान्तं संपदः, गुणलुब्धाः संपदः स्वयमेव वृणते, न तु वृणुते। व्रियवर्णे इति धातुः स्वादिः उभयपदी, वृणोति वृणुते इति रूपं भवति। अग्रे स्तु, ष्टुय स्तुतौ, अदादिः उभयपदी, स्तौति स्तवीति, स्तुते स्तुवीते। द्रु, द्रुगतौ भ्वादिः द्रवति, श्रुगतौ भ्वादिः स्रवति। अग्रे श्रु, श्रु श्रवणे, श्रुवः श्री च इति सूत्रेण श्नु विकरणः शृणोति। एते धातवः सन्ति। एतेषु ब्री शब्देन बोध्यमानौ ब्रिङ् ब्रियौ द्वौ धातु विहाय अन्ये सर्वे धातवः अनुदात्ताः सन्ति। क्रे श्री भ्री स्तु द्रु श्रु श्रु, एभ्यः शब्देभ्यः बोध्यमानाः ये धातवः सन्ति ते सर्वे अनुदात्ताः सन्ति। अतः अनुदात्तत्वात् तेभ्यः धातुभ्यः परस्य लिडादेशस्य वलार्ध्यार्धातुकस्य इण निषेधः एका च उपदेशेनुदात्तात् इति सूत्रेण सिद्ध एव। द्वौ धातु स्तः सेट्कौ उदात्तौ ब्रिङ् ब्रियौ, ब्रि शब्देन गृह्यमाणौ, तदर्थं स्यात्। ताभ्यां धातुभ्यां परस्य लिटः इण निषेधार्थं स्यात्। यदि एवं उच्यते तर्हि वक्तव्यं न, तदर्थमपि नास्ति। कुतः? यतोहि षेट्काभ्याम् अपि आभ्यां धातुभ्यां परस्य कितः लिडादेशस्य इण निषेधः सिद्ध एव। येन सूत्रेण श्रीकः किति, श्रियः उगन्ताच्च परयोः गित् कितोः इण न स्यात्। श्रीकः किति इति सूत्रेण किं क्रियते? श्रियः धातोः उगन्ताच्च धातोः परस्य, षेट्कात् धातोः परस्य गित् कितौ यौ प्रत्ययौ बलाद्यार्धातुकौ तयोः इण निषेधः क्रियते। अतएव श्रितः, श्रितवान्, श्रित्वा, श्रित्वा त्यक्त्वा प्रत्ययः कित्, श्रितः श्रितवान् अत्र अक्तौ प्रत्ययः क्तवतु प्रत्ययः कित्, तेषाम् इण निषेधो भवति। भूधातोः, भूधातुः उगन्तः अस्ति, तस्य क्त्वायां किं रूपं भवति? भूत्वा। अक्तौ प्रत्यये भूतः, क्तवतु प्रत्यये भूतवान्, तत्र सर्वत्र इण निषेधो भवति। एवं लू धातोः लूत्वा, क्तौ प्रत्यये लूनः, लुआदिभ्यः इति तकारस्य नकारः लूनवान्। तथैव लिडादेशः अपि कित् भवति, असंयोगात् लिट् कित्, असंयोगात् परः यः अपित् लिट् स कित् भवति। ये बलाद्यार्धातुकाः लिडादेशाः सन्ति, वसः स्थाने वादेशः, मसः स्थाने मादेशः, थासः स्थाने से इति आदेशः, ध्वं प्रत्ययः वहि मही प्रत्ययौ, एते सर्वे कितः सन्ति? असंयोगात् लिट् कित् इत्यनेन एतेषां कित् संज्ञा अस्ति। अतः कित्वात् षेट्काभ्याम् अपि ब्रिङ् ब्रिय धातुभ्यां
परेषां लिडादेशानां कित्वात् श्रुकः किति इति सूत्रेण निषेधः इण निषेधः सिद्ध एव। केवलं शिपः आदेशः थल कित् नास्ति, यतोहि शिप पित् वर्तते, पित् किन्न भवति, अपित् किद् भवति। शिपः आदेशः एकः थल वर्तते, लिडादेशः यः कित् नास्ति, तस्य इण निषेधः अप्राप्तः। किं तदर्थमेव इदं सूत्रं कर्तव्यम्। प्रियः धातोः परस्य थलः इण निषेधार्थम् एतावत् सूत्रं कर्तव्यं। क्री श्री भ्री भ्री स्तु द्रु श्रु श्रुवोलिति। यदि तत्र इण निषेधः कर्तव्यः अपि तर्हि तदर्थं किं सूत्रं विधातव्यं? ब्रियो थलि, ब्रियो थलि। ब्रियः धातोः परस्य थलः इण न स्यात् इत्यर्थः। परन्तु वस्तुतः तदपि न कर्तव्यम्, यतोहि व्री धातोः थलि लोके इडागमो भवत्येव। कथं भवति? तत्र इडागम निषेधो न भवति। थलः इडागमः भवत्येव, इष्ट एव, तस्य निषेधो न इष्टः। व्रियः धातोः परस्य थलः इण निषेधः इष्टो नास्ति, अपितु विधातव्य एव अस्ति। कथं? मूले एव ग्रन्थतः उक्तम् अस्ति। व्रिय धातुः निरूपण प्रसंगे छान्दसं सूत्रं वर्तते। बभूथा ततंभ ततंथ जगृंभ भवर्थेति निगमे इति सूत्रमस्ति। निगमे वेदे एते प्रयोगाः निपातनात् साध्यन्ते। बभूथ अथवा बभूथा ततंथ जगृंभ ववर्थ। ववर्थ इति वेदे निपातनात् साध्यते। तत्र निपातनात् थलः इडभावः उक्तः। तेन किं ज्ञाप्यते? अर्थात लोके ब्रियः धातोः परस्य थलः इड भवति। तेन किं रूपं भवति? ववरिथ। तत्र तु इड भवत्येव, तदर्थमपि सूत्रं नास्ति आवश्यकम्। एवं च येषां येषाम् इण निषेधः क्रियते क्रिश्री भ्री इत्यादि सूत्रेण, तेषां तेषाम् इण निषेधस्तु पूर्वतः सिद्ध एव वर्तते। तर्हि इदं सूत्रं किमर्थं, किं प्रयोजनम्? जानन्ति भवन्तः। सिद्धे सति आरम्भो नियमार्थः। इण निषेधे पूर्वतः एव सिद्धे यद् अनेन सूत्रेण इण निषेधः क्रियते, स निषेधः वस्तुतः नियमार्थः अस्ति। अनेन सूत्रेण नियम्यते। किं नियम्यते? तस्य नियमस्य कः आकारः, नियमस्य किं स्वरूपं, तदुच्यते स्वयं ग्रन्थकृता। क्रादीनां चतुर्णां ग्रहणं नियमार्थम्। प्रकृत्याश्रयः प्रत्ययाश्रयो वा यावान् इण निषेधः स लिटि चेत् तर्हि क्रादिभ्य एव नान्येभ्यः इति नियमस्वरूपम्। इण निषेधः द्विविधः। एकः प्रकृत्याश्रयः, प्रकृतिम् आश्रित्य यः इण निषेधः क्रियते। यथा एकाच उपदेशे नुदात्तात्। अनेन सूत्रेण प्रकृतिम् उपदेशे यः एकाच धातुः अनुदात्तश्च, तस्मात् परस्य बलाद्यार्धातुकस्य इडागमो न भवति। अत्र निषेधे किं निमित्तं? प्रकृतिः। अयं प्रकृत्याश्रयः निषेधः। यथा क्री श्री भ्री एते धातवः उपदेशे एकाचः अनुदात्ताः सन्ति, अतः एभ्यः धातुभ्यः परस्य बलाद्यार्धातुकस्य इण निषेधः एकाच उपदेशे नुदात्तात् इति सूत्रेण यो भवति स प्रकृत्याश्रयः निषेधः। एवं कश्चन निषेधः
प्रत्ययाश्रयो भवति। यथा ब्रिंग ब्रियौ धातु सेट्कौ वर्तेते, ताभ्यां धातुभ्यां परस्य कितः प्रत्ययस्य बलाद्यार्धातुकस्य यः इण निषेधः श्रीका किति इति सूत्रेण क्रियते स निषेधः प्रत्ययाश्रयः। प्रत्ययं गितं कितं च आश्रित्य अयं निषेधः अस्ति। प्रकृत्याश्रयो वा निषेधः प्रत्ययाश्रयो वा निषेधः। यदि लिपि भवति तर्हि क्रादिभ्यः एव चतुर्भ्यः धातुभ्यो भवति। अत्र सूत्रे क्री श्री भ्री व्री इति चत्वारः, स्तु द्रु श्रु श्रु इति चत्वारः। तत्र भागद्वयं कृत्वा प्रथमं क्री श्री भ्री व्री व्री इति ग्रहणेन क्रादिग्रहणेन नियमः बोध्यते। तदनन्तरं स्तु द्रु इत्यादीनां ग्रहणं किमर्थम् इति स्वयं ग्रंथकारेण अग्रे वक्ष्यते एव, अनुपदम् एव। प्रथमं क्रादीनां चतुर्णां क्री श्री भ्री व्री इत्येतेषां ग्रहणं नियमार्थं नियमः कः? प्रकृत्याश्रयो वा प्रत्ययाश्रयो वा यः कोऽपि इण निषेधः अस्ति स निषेधः यदि लिटि लकारे भवति तर्हि क्रादिभ्य एव धातुभ्यो भवति, चतुर्भ्य एव भवति। अन्ये ये धातवः सन्ति अनुदात्ताः वा उदात्ताः वा येषां प्रकृत्याश्रयो वा निषेधः प्राप्तः प्रत्ययाश्रयो वा निषेधः प्राप्तः स निषेधः लिटि न भवति। नियमस्वरूपं ज्ञातं तेन किं भवति? तेन क्रादिभिन्नाः ये धातवः, यथा क्रादिभिन्नः धातुः अनुदात्तः पच धातुः, तस्य लिटि इन् निषेधो न भविष्यति। अनेन क्रादिनियमेन निषेधं बाधित्वा इडागमो भविष्यति। तर्हि पच धातोः उत्तम पुरुष द्विवचने वसि बसः स्थाने वा देशे किं रूपं भविष्यति? इडागमे कृते पेचिव, बहुवचने पेचिम। भज धातोः भेजिव भेजिम, यज धातोः ईजिव संप्रसारणं भवति ईजिम। वस धातोः ऊशिव ऊशिम, वप धातोः ऊपिव ऊपिम, भिद धातोः बिभिदिव बिभिदिम, छिद धातोः चिच्छिदिव चिच्छिदिम। एतेषु सर्वेषु अनेन क्रादि नियमेन इडागमो भवति। यदि अयं नियमः न स्यात् तर्हि एतादृशेषु प्रयोगेषु इडागमः कथं स्यात्? तेषु प्रयोगेषु क्रादिभिन्नाः ये धातवः सन्ति तेषु सर्वेषु इडागम विधानार्थम् इदं सूत्रं वर्तते। चतुर्भ्यः एव धातुभ्यः लिटि इण न भवति। त्रिधातोः चकर्थ चक्रिव चक्रिम, श्री धातोः ससर्थ सश्रिव सश्रिम, भ्री धातोः बभर्थ बभृडिव बभृडिम, व्री धातोः उक्तं थलितु वेदे बभर्थ इति निपातनात् लोके इद् भवत्येव बभरिथ, वसिमसि न भवति बभ्रिव बभ्रिम इति। एतेषु एव प्रयोगेषु इडागमो न भवति। अन्यत्र सर्वत्र लिडादेशस्य बलाद्यार्धातुकस्य अनेन क्रादिनियमेन इडागमः सिद्धो भवति। अतः विधानार्थम् इद् विधानार्थम् इदं सूत्रम्। अयम् अजेः आदेशः यः वि इति धातुः वर्तते सोऽपि क्रादिभिन्नः। अतः अस्मात् धातोः परस्य बलाद्यार्धातुकस्य लिडादेशस्य फलः इट् प्राप्तः भवति क्रादिनियमेन।
क्रीश्री भ्रीभ्री स्तुद्रु सुश्रुवो लिति इति सूत्रेण यह क्रादि नियमः क्रियते प्रकृत्याश्रयः प्रत्ययाश्रयो वा यावान् निषेधः शालिति चेत् तर्हि क्रादिभ्यः एव नान्येभ्यः इति नियमेन क्रादिभिन्नः यः विधातुः तस्मात् परस्य थलः इडागमः प्राप्तः। पुनः अग्रे भारद्वाज नियमः अवक्ष्यते तेन भारद्वाज नियमेन विकल्पो भविष्यति इति पश्चात् कथनीया कथा। इदानीं तु एतावदेव जानन्तु यत् फलः इडागमः क्रादिनियमेन प्राप्तः। इदानीम् अग्रे स्तुद्वादयः चत्वारः धातवः किमर्थम् उक्ताः इति वक्तव्यम्। तत् उच्यते स्वयं ग्रन्थकारेण किमुच्यते ततश्चतुर्णां ततः माने तेभ्यः अन्येषां तेभ्यः क्री श्री भ्री भ्रीभ्यः अन्ये ये धातवः सन्ति ते कति सन्ति चत्वारः सन्ति के सन्ति स्तु द्रु श्रु श्रु एते सन्ति। एतेषां ग्रहणं किमर्थम् अस्ति उच्यते खलि भारद्वाज नियम प्रापितस्य परस्मैपदे मध्यम पुरुषैक वचने शिवादेशे थलि भारद्वाज नियमेन इड विकल्पः प्राप्तो भविष्यति। स्तु द्रु श्रु श्रु इत्येतेषां चतुर्णां क्रादि नियमेन इडागमः प्राप्तः तं प्राप्तम् आगमं बाधित्वा अग्रे वक्ष्यमाणेन अचस्तास्वत्थल्यनितो नित्यम् इति सूत्रेण पुनः थलः इडागम निषेधः प्राप्तो भविष्यति। तमपि निषेधं बाधित्वा ऋडितो भारद्वाजस्य सोपि नियमः तेन नियमेन विकल्पेन इडागमः प्राप्तो भविष्यति। तेन भारद्वाज नियमेन प्राप्तः यः वैकल्पिकः इडागमः तमपि इडागमं बाधित्वा निषेधार्थम् एतेषां चतुर्णां ग्रहणम् अस्ति। खलि किंच वमयोः प्रत्यययोः क्रादिनियमेन प्राप्तः यः इडागमः तस्यापि बाधो भविष्यति। अतः एतेषां चतुर्णां स्तु द्रु श्रु श्रु इत्येतेषां खलि अपि व प्रत्यये अपि म प्रत्यये अपि खलि भारद्वाज नियमेन प्रापितः इडागमः न भविष्यति किंच वमयोः क्रादि नियमेन प्राप्तः इडागमः न भविष्यति। ष्टुय धातुः हित्वात् उभयपदी वर्तते तस्य आत्मनेपदे थासः आदेशे से इति प्रत्ययस्य ध्वं प्रत्ययस्य वहि मह्योः प्रत्यययोश्च प्राप्तः यः इडागमः सोऽपि अनेन वारयिष्यते। अतः स्तु धातोः परस्मैपदे मध्यम पुरुषैक वचने किम रूपम भविष्यति तुष्टुथ। उत्तम पुरुष द्विवचन बहुवचनयोः तुष्टुव तुष्टुमा। एवं द्रु धातोः दुद्रोथ दुद्रुव दुद्रुम। श्रु धातोः शुश्रोथ शुश्रुव शुश्रुम। श्रु धातोः शुश्रोथ शुश्रुव शुश्रुमा। एवं च स्तुद्रुवादीनां प्रयोजनम् अपि उक्तं किं खलि भारद्वाज नियम प्रापितस्य इतः निषेधार्थम्। बमादिषु बमादिषु इत्यत्र आदि शब्देन आत्मनेपदे से द्वे वहि महि एते प्रत्ययाः ग्राह्याः। तेषु क्रादि नियम प्रापितस्य इतो निषेधार्थम्। क्रादि नियमेन प्राप्तः यः इडागमः तस्यापि निषेधो भवति। उदाहरणानि तु सर्वाणि चतुर्णाम् अपि धातूनाम् उक्तानि एव। आत्मनेपदे ष्टुय् धातोः उदाहरणम् अपि ज्ञातव्यम्। आत्मनेपदे मध्यम पुरुषैक वचने थासः से आदेशे तुष्टुषे बहुवचने मध्यम पुरुष बहुवचने तुष्टुद्वे उत्तम पुरुष द्विवचने बहुवचने च तुष्टुवहे तुष्टुमहे तत्रापि इण निषेधो भवति अनेन सूत्रेण। एवं च मन्ये
अस्य सूत्रस्य व्याख्या संजाता भवद्भिः अवगता। यदि कश्चन प्रश्नो भवेत् तर्हि प्रष्टव्यः अद्य वा अग्रिमे पाठे वा। अत्र अत्रैव पाठविरामो विधेयः। ओम शांति शांति शांति।